शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्यायं पठामः। मध्ये किञ्चित् कालं यावत् अहं प्रवासे आसम्, अतः तत्र प्रकोष्ठस्य वातावरणम् अन्यत् आसीत्। प्रकोष्ठं सम्यक् नासीत्, परन्तु किञ्चिदिव अध्यापनमपि प्राचलत्। परन्तु अत्र इदानीं स्वगृहं प्राप्तोऽस्मि, स्वदेशं प्राप्तोऽस्मि इति कारणात् पूर्ववातावरणमेव अत्र दृश्यते। उभयत्र भगवद्गीतायाः बोधनम्, अत्र शङ्कराचार्याः इत्येवं पूर्ववातावरणमेव अत्र दृश्यते। इदानीं वयं पुनः यत्र स्थगितमासीत् ततः आरभ्य पठिष्यामः। पूर्वकक्षायां किं दृष्टम् इत्युक्ते यद् अष्टादशाध्याये नवपञ्चाशत्तमश्लोकः यद् अहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैव व्यवसायस्ते प्रकृतिस्वां नियोक्ष्यति इति अत्र अयं श्लोकः पठितः। षष्टितमश्लोकः इदानीं पठनीयः, स्वभावजेन कौन्तेय इति। अत्र विषयः कः? विषयः एवमस्ति, अत्र स्वभावप्रभवैः गुणैः मनुष्यः कर्माणि करोति इति खलु विषयः। स्वभावप्रभवैः गुणैः इत्युक्ते स्वभावप्रभवैः गुणैः इति कुत्र? एकचत्वारिंशत्तमश्लोके स्वभावप्रभवैर्गुणैः इति एकचत्वारिंशत्तमश्लोके शङ्कराचार्यैः व्याख्यातः शब्दः। स्वभावः इत्युक्ते स्वभावः, प्रभवः इत्युक्ते कारणं। स्वभावः कारणं येषां ते गुणाः, अर्थात् सत्त्वरजस्तमो गुणाः इति। सत्त्वरजस्तमो गुणानां प्रभावादेव अस्माकं प्रवर्तनं भवति। सर्वं प्रवर्तनम् अस्माकं, सर्वं प्रवर्तनं, सर्वं वर्तनं गुणानाम् अनुसारेण एव भवति खलु। स्वभावप्रभवैः गुणैः। अत्र अर्जुनस्य स्वभावः कः इत्युक्ते क्षत्रियस्वभावः। स्वभावानुसारेण एव मनुष्यः कर्माणि करोति इति। अत्र अत्र स्वभावजेन कौन्तेय पूर्वश्लोके किमुक्तं? मनुष्यः स्वभाव यथा तस्य स्वभावः भवति तदनुसारेण एव कर्माणि करोति इति खलु। अतः अर्जुनः किम् अकरोत्? स्वभावविरुद्धं कर्तुम् ऐच्छत्। स्वभावविरुद्धम् अर्थात् क्षत्रियस्वभावविरुद्धं ब्राह्मणधर्मम् आचरितुम् ऐच्छत्। अहं क्षत्रियधर्मं न अनुतिष्ठामि, न योत्स्ये इति गोविन्द उक्त्वा तूष्णीं बभूवः इति द्वितीयाध्याये अस्माभिः दृष्टं खलु। एवं न योत्स्य इति उक्तवान् सः। एवं पूर्वश्लोके यद् अहङ्कारमाश्रित्य न योत्स्य इति मन्यसे इति श्लोकः पठितः खलु पूर्वकक्षायां। तत्र विषयः कः? अहङ्कारमाश्रित्य इत्युक्ते स्वभावः भवतु, परन्तु अहं करिष्यामि, अहं स्वभावः मम क्षत्रियस्वभावः भवतु, तथापि अहं ब्राह्मणधर्मम् अनुतिष्ठामि इति यदि अहङ्कारमाश्रित्य त्वं न योत्स्ये इति मन्यसे, मिथ्या एव तव व्यवसायः। मिथ्या इत्युक्ते निष्फलः। सः सः निश्चयः, तव निश्चयः निष्फलः भविष्यति इत्येवम्। कथं, कस्मात् निष्फलं भविष्यति? इत्युक्ते प्रकृतिः एव त्वां नियोक्ष्यति। प्रकृतिः इत्युक्ते तव स्वभावः, क्षत्रियस्वभावः एव त्वां युद्धे प्रयोजयिष्यति, युद्धे प्रेरयिष्यति इति तत्र उक्तमासीत्। अत्र विषयः किं द्रष्टव्यम्? कश्चित् अहङ्कारमाश्रित्य अहं कर्ता, अहमेव करिष्यामि इति चिन्तयित्वा मोहवशात् स्वभावं कर्म त्यजति। स्वभावजं कर्म त्यजति, अर्थात् स्वधर्मस्य त्यागः। यथा अर्जुनः इदानीं न योत्स्ये इति उक्तवान्, एवं स्वधर्मस्य त्यागः करोति। अनन्तरं च कश्चित् अन्यः कर्मयोगं करोति। कर्मयोगम् इत्युक्ते ईश्वरार्पणबुद्ध्या कर्म यद्यपि सः ज्ञानी नास्ति, तथापि ईश्वरार्पणबुद्ध्या कर्माणि कर्तुम् इच्छति। तदेव अत्र विषयः। स्वधर्माचरणं निष्कामकर्म, अर्थात् कर्मफलं नेच्छति। निष्कामबुद्ध्या सः
स्वधर्मम् आचरति। तत् द्वितीयः पक्षः। अन्यः पक्षः कः इत्युक्ते कश्चित् ज्ञानी भवति, कश्चित् ज्ञानी भूत्वापि कर्माणि करोति, लोकसङ्ग्रहार्थं सः कर्माणि करोति चेत् तत् ज्ञानिकर्म इति भवति खलु। ज्ञानिदृष्ट्या तत् अकर्म एव, परन्तु लोकदृष्ट्या तत् कर्म इव। लोकदृष्ट्या कर्म, परन्तु ज्ञानिदृष्ट्या अकर्म इति अत्र ज्ञातव्यम्। एवं तत्र त्रयः पक्षाः सन्ति, तान् द्रष्टुं वयं शक्नुमः। अत्र विषयः अहङ्कारमाश्रित्य अहं न योत्स्ये इति यदि त्वं मन्यसे, तथापि प्रकृतिः त्वां नियोक्ष्यति, युद्धे प्रेरयिष्यति इति उक्तवान्। अनन्तरश्लोके अपि एवमेव वदति। तदेव शब्दान्तरैः श्रीकृष्णः वदति। षष्टितमश्लोके 60 श्लोक नंबर 60 षष्टितमश्लोके श्रीकृष्णः शब्दान्तरैः एवमेव वदति। श्रीनिवास कृपया पठतु। तथैवाचार्य स्वभावजेन। स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्। स्वभावजेन हे कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं न इच्छसि नेच्छसि कर्तुं न इच्छसि यत् मोहात् करिष्यसि अवशः अपि तत् इति अत्र पदविभागः। अन्वयः कः? हे कौन्तेय इति सम्बोधनं। स्वभावजेन स्वेन कर्मणा निबद्धः, स्वभावजेन स्वेन कर्मणा निबद्धः इत्युक्ते निबद्धः सन् इति। निबद्धः सन् यदि त्वं मोहात् मोहवशात् कर्तुं न इच्छसि, स्वभावजेन कर्मणा निबद्धः यत् त्वं मोहात् कर्तुं नेच्छसि, मोहात् कर्तुं नेच्छसि, तत् अवशः अपि करिष्यसि इति। अवशः कथं करिष्यसि इत्युक्ते मिथ्यैव व्यवसायस्ते, प्रकृतिः त्वां नियोक्ष्यति इति पूर्वश्लोके उक्तवान् खलु। एवमेव यद्यपि त्वं न इच्छसि तथापि त्वं करिष्यसि एव इति श्रीकृष्णः स्पष्टतया वदति। इदानीं पश्यामः स्वभावजेन। स्वभावः इत्युक्ते कः कः स्वभावः? क्षत्रियस्वभावः। स्वभावजेन कर्मणा, स्वभावजेन स्वेन कर्मणा इत्युक्ते क्षत्रियकर्मणा। क्षत्रियकर्म इत्युक्ते किं? शौर्यं, तेजः, दाक्ष्यम् इत्यादीनि सर्वे इत्यादि गुणाः सर्वे उक्ताः खलु। शौर्यं, तेजो, धृतिर्दाक्ष्यम् इत्यादि गुणाः, दानम्, ईश्वर भावित्वम् इत्यादि इत्यादि गुणाः तत्र उक्ताः खलु। ते गुणाः सन्ति अर्जुने। हे कौन्तेय, हे कौन्तेय इत्यपि तत्र सार्थकं सम्बोधनम्। अस्मिन् सन्दर्भे अत्यन्तं सार्थकं सम्बोधनं। कस्मात् कारणात्? त्वं कुन्तीपुत्रः। कुन्ती इत्युक्ते वीरनारी, वीरमाता सा। सा अर्जुनं, कुन्ती युधिष्ठिरं पूर्वं युद्धात् प्राक् किं भवति? युद्धात् प्राक् कुन्त्याः सन्देशं स्वीकृत्य श्रीकृष्णः गच्छति। कुन्त्याः सन्देशः कः इत्युक्ते युधिष्ठिरम् उद्दिश्य सा वदति, त्वं श्रोत्रियैव वेदवादान् भाषसे, त्वं क्षत्रियैव क्षत्रिय न श्रोत्रियवत् धर्मवचनानि वदसि, तत् परित्यज्य त्वया युद्धं करणीयम् इति सा सम्यक् स्पष्टतया वदति। निष्ठुरतया, न केवलं स्पष्टतया अपि तु निष्ठुरतया वदति। एवं कुन्तीपुत्रः, वीरमाता, युधिष्ठिरं पूर्वम् अधिक्षिप्तवती सा। एवं त्वं कौन्तेयः, कुन्तीपुत्रः, वीरपुत्रः इत्यादि इत्यादि अत्र अर्थाः तत्र दृश्यन्ते। एवं हे कौन्तेय, स्वभावजेन कर्मणा, क्षत्रियकर्मणा निबद्धः, निश्चयेन बद्धः। सर्वे जनाः अपि स्वभावेन कर्मणा अथवा स्वभावेन निबद्धाः सन्ति। स्वभावजेन कर्मणा निबद्धाः सन्ति। यदि मम स्वभावः उदाहरणतया चत्वारः वर्णा एव सन्ति खलु, ब्राह्मण, क्षत्रिय, वैश्य, शूद्रः इति चत्वारः वर्णा एव। कुलमिति अन्यत्, तद्विषये महती चर्चा कृता अस्माभिः। कुलम् अन्यत्, वर्णम् अन्यत् इति अस्माभिः महती चर्चा पूर्वश्लोकेषु कृता। इदानीं तत्र न गमिष्यामः। परन्तु अत्र विषयः कः? स्वभावजं कर्म अस्मान् बध्नाति। बध्नाति इति कथं बध्नाति इत्युक्ते
सर्वेषु अग्रिमकार्येष्वपि अस्माकं स्वभावानुसारेण एव वयं कर्माणि कुर्मः। तेषां संस्काराः भवन्ति, सर्वेषां कर्मणां संस्काराः भवन्ति। संस्काराः पुनः अस्मान् कर्मसु प्रचोदयन्ति। संस्काराणाम् अनुसारेण वयं नूतनेषु कर्मसु वयं प्रवृत्ताः भवामः। एवम् अस्माकं भवति खलु। मनुष्यः स्वभावजेन कर्मणा एव निबद्धः भवति। कदाचित् किं भवति, कदाचित् मोहवशात् कदाचित् मोहवशात् तत् कर्म त्यक्तुम् इच्छति। यद्यपि स्वभावजं कर्म वर्तते, स्वधर्मः अपि वर्तते, तथापि मोहवशात् कदाचित् मनुष्यः किं करोति, अहं न एवं न करिष्यामि इति चिन्तयति। परन्तु तथापि किं भविष्यति, तथापि प्रकृतिः त्वां नियोक्ष्यति इति उक्तरीत्या प्रकृतिः पुनः आगत्य पुनः तं नियोक्ष्यति एव। कर्तुं नेच्छसि यन्मोहात् यत् त्वं न इच्छसि, यत् त्वं मोहात् कर्तुं न इच्छसि, मोहवशात्। मोहवशात् इत्युक्ते किं, स्वधर्मस्य परित्यागः एव मोह। मोह इति मुहुः धातोः अर्थः कः, मुहुः वैचित्र्ये इति। अनालोच्य मोहवशात् इत्युक्ते शङ्करभाष्ये अविवेकतः, अविचारपूर्वकम् अविवेकतः इति ते लिखन्ति। विवेकं न कृतवान्, स्वधर्मः कः, यदि सम्यक् निश्चयः न गृहीतः, न स्वीकृतः, अत एव मोहः इति। यदा सम्यक् निश्चयः न भवति तदानीं मोहः एव इति वदामः खलु। एवं यत् त्वं मोहवशात् कर्तुं न इच्छसि, अवशः अपि करिष्यसि। अवशः इत्युक्ते परवशः इति। शङ्करभाष्ये परवशः इति शब्दः भवति। स्ववशेन न भविष्यसि, स्ववशेन न भविष्यसि, परन्तु परवशः भविष्यति। अत्र परवशः इत्युक्ते किं, प्रकृतेः वशः इति। प्रकृतिः परवशः इत्युक्ते परवशः, परवश इति शब्दं वयं तेलुगुभाषायामपि तस्य प्रयोगः वर्तते। तस्य शब्दस्य परवशः इत्युक्तौ अयं परवशः जातः, नाट्यं दृष्ट्वा अथवा किमपि सुन्दरं वस्तु दृष्ट्वा सः परवशः जातः इत्युक्ते स्ववशे नास्ति, स्ववशे नास्ति, अन्यस्य वशे वर्तते इति परवशः शब्दस्य अर्थः। एवं त्वं परवशः भूत्वा करिष्यसि इत्युक्ते त्वं प्रकृतेः वशो भूत्वा करिष्यसि। कथं, यः कश्चित् आगत्य त्वाम् अधिक्षिपति, यः कश्चित् आगत्य अरे अर्जुनः अयं भीरुः क्लीबः युद्धात् पलायितः इति कश्चित् अधिक्षिपति चेत् तव क्षत्रियस्वभावः पुनः उद्रिक्तो भवति। क्षत्रियस्वभावः त्वयि यः स्वभावः वर्तते, सः स्वभावः पुनः उत्तेजितः भवति। एवं भूत्वा एवं त्वम् अवश्यं पुनः आगमिष्यसि इति अत्र विषयः। करिष्यसि, अवशः अपि। तत् यावत्पर्यन्तं प्रकृतेः गुणानां वशे वयं भवामः, यावत्पर्यन्तं प्रकृतेः गुणानां वशे भवामः, तावत्पर्यन्तम् अहमिति अभिमानः वर्तते। अहं क्षत्रियः, अहं ब्राह्मणः, अहम् एवम् इति अभिमानः वर्तते खलु। तदभिमानवशात् कुर्मः। यदि गुणातीतः भवति, यदा ज्ञानी भवति, तदानीं प्रकृतेः वशे न वर्तते। ज्ञानी एव प्रकृतेः वशे न वर्तते। गुणातीतः इत्युक्ते ज्ञानी खलु खलु आत्मज्ञानी। आत्मज्ञानी प्रकृतेः गुणानां वशे न वर्तते। परन्तु अत्र अर्जुनः आत्मज्ञानी नास्ति, अनात्मज्ञः। अर्जुनः अनात्मज्ञः एव, अतः प्रकृतेः वशे एव वर्तते। अत एव प्रकृतेः वशे एव आगमिष्यति इति श्रीकृष्णस्य तत्र किं सन्देशः इति वक्तुं शक्नुमः। अर्जुनाय कर्मयोगः एव युक्तः, कर्मयोगः एव अर्जुनाय युक्तः इति श्रीकृष्णस्य सन्देशः अस्मिन् श्लोके। अनन्तरश्लोकं पठतु श्रीनिवास। देवाचार्य। ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति, भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। अत्र ईश्वर इति प्रसक्तिः द्रष्टव्यः, अस्माभिः द्रष्टव्या। ईश्वरस्य प्रसक्तिः वर्तते। पूर्वश्लोकेषु किम् उक्तं, पूर्वश्लोकेषु इत्युक्ते श्लोकद्वये यदहङ्कारमाश्रित्य इति, स्वभावजेन कर्म कौन्तेय इति, एवमेव 59 and 60 नवपञ्चाशत्तमश्लोकः, एवमेव 60तमश्लोकः। श्लोकद्वयेन किम् उक्तम्, अहङ्कारमाश्रित्य न योत्स्यति इति मन्यसे, प्रकृतिः त्वां नियोक्ष्यति इति प्रकृतिशब्दः तत्र उपयुक्तः। अनन्तरश्लोकेऽपि 60तमश्लोकेऽपि
स्वभावजेन कौन्तेय निबद्धः इति स्वभावजं कर्म इति स्वभावः इत्युक्ते प्रकृतिः स्वभावः प्रभवः येषां कः प्रकृतिः इत्यपि अर्थः दत्तः खलु। अत्र प्रकृतेः प्रस्तावः आसीत्, पूर्वश्लोकद्वये प्रकृतेः प्रस्तावः आसीत्। इदानीम् ईश्वरस्य प्रस्तावः वर्तते। अत्र अत एव मधुसूदनसरस्वत्याः व्याख्यायां ते लिखन्ति पूर्वश्लोकद्वये प्रकृतिपारतन्त्र्यम् उक्तम् इति ते लिखन्ति। यदि मधुसूदनसरस्वत्याः अवतारिकां पश्यामः चेत् मधुसूदनसरस्वत्याः व्याख्यायाम् एवं वर्तते। स्वभाव अधीनताम् उक्त्वा ईश्वराधीनतां विवृणोति इति ते लिखन्ति। स्वभावाधीनताम् उक्त्वा ईश्वराधीनतां विवृणोति। अत्र साङ्ख्याः किं वदन्ति? साङ्ख्यमते निरीश्वर साङ्ख्यमपि वर्तते, सेश्वर साङ्ख्यमपि वर्तते। परं तत्र अस्मिन् ग्रन्थे अस्माकं भगवद्गीतायां सेश्वर साङ्ख्यं स्वीकृतं, न तु निरीश्वर साङ्ख्यं। निरीश्वर साङ्ख्यम् इत्युक्ते ईश्वरस्य प्रसक्तिः एव नास्ति, केवलं प्रकृतिः वर्तते, प्रकृतिः पुरुषः इत्येवं वर्तते, प्रकृतिः एव सर्वत्र नियन्ता इत्येवं प्रकृतेः प्राधान्यं वर्तते खलु। परन्तु तत्र ईश्वरस्य प्रसक्तिः आगच्छति। ईश्वरः अत्र श्रीधरव्याख्यायामपि एवमेव लिखितमस्ति। श्रीधरव्याख्यायां श्रीधरः लिखति साङ्ख्यादिमते साङ्ख्यादिमते न प्रकृतिपारतन्त्र्यं स्वभावपारतन्त्र्यं कर्मपारतन्त्र्यं च उक्तम् इति ते लिखन्ति। स्वभावमतानुसारेण साङ्ख्यादिमतानुसारेण एवं प्रकृतिपारतन्त्र्यम् उक्तं। प्रकृतिपारतन्त्र्यमित्युक्ते त्वं प्रकृतेः वशे असि इति। त्वं प्रकृतेः वशे त्वम् असि इत्येवं स्वभावस्य वशे असि इति। तव कर्मापि परतन्त्रमेव भवति इति उक्तम्। इदानीं किम् ईश्वरपारतन्त्र्यं वक्तव्यमिति। अत्र इदानीम् ईश्वरस्य पारतन्त्र्यम्। ईश्वरस्य प्रकृतेः सम्बन्धः कः? प्रकृतिः इत्युक्ते माया। मायां वशीकृत्य ईश्वरः सृष्टिं करोति खलु। मायां वशीकृत्य माया किं मायायाः वशे नास्ति। मायां वशीकृत्य ईश्वरः वर्तते, मायायाः वशे नास्ति इति अस्माभिः द्रष्टव्यः। अत एव ईश्वरः सर्वभूतानाम् इति ईश्वरस्य प्रसक्तिः अत्र वर्तते इति अत्र विषयः। पूर्वश्लोकद्वये प्रकृतेः तत्र साङ्ख्यमतानुसारेण तत्र प्रकृतेः प्राधान्यमुक्तम्। इदानीम् ईश्वरस्य प्रसक्तिः श्रीकृष्णः वदति इति। अत्र द्वयोः अपि मेलनं जातम्। अस्माकं वेदान्तशास्त्रे साङ्ख्यमतानुसारेण ये विषयाः उक्ताः ते अपि अत्र स्वीकृताः एव। साङ्ख्यमते ये विषयाः उक्ताः ते विषयाः अत्रापि स्वीकृताः इति। यावत्पर्यन्तं सिद्धान्तेन सह विभेदः न भवति तावत्पर्यन्तं स्वीकृतमेव इति, अङ्गीकार्यमेव इति। अत्र इदानीं श्लोकं पश्यामः चेत् ईश्वरः सर्वभूतानां हृद्देशे हे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। सुलभः शब्दः एव। ईश्वरः इत्युक्ते अत्र किम्? ईश्वरः इत्युक्ते शङ्कराचार्याः लिखन्ति किम् ईशनशीलः नारायणः इति। अत्र यदा यदा यत्र यत्र ईश्वर इति शब्दः भवति तत्र पार्वत्याः भर्ता इति न स्वीकरणीयमिति वयं जानीमः खलु। ईश्वरः इत्युक्ते ईशनशीलः, ईशे इति, ईष्टे इति वर्तते खलु। एवम् ईशनशीलः नारायणः। नारायणः इत्यत्रापि नारायणः कश्चित् विष्णुः, महाविष्णुः तत्र क्षीरसागरे वसति इति न स्वीकरणीयम्। तत्र शुद्धब्रह्म इत्येव स्वीकरणीयम्। अत्र शुद्धब्रह्म इति साक्षात् सृष्टिरचनायां न प्रविशति खलु। अत्र ईश्वरः इत्युक्ते मायावच्छिन्नं चैतन्यम् ईश्वरः खलु। तद्विषये तदपि स्मर्तव्यम्। ईश्वरः नारायणः इत्युक्ते साक्षात् परब्रह्म इति न स्वीकरणीयम्, परन्तु ईशनशीलः। साक्षात् परब्रह्म इत्युक्ते सत्यं ज्ञानमनन्तं ब्रह्म, शुद्धचैतन्यस्वरूपं, तत्र किमपि कर्म नास्ति। अतः ईश्वरः किं करोति? सर्वभूतानाम् अर्थात् सर्वप्राणिनां हृद्देशे। हृत् इत्युक्ते फिजिकल् हार्ट् इति न स्वीकर्तव्यं। हृत् इत्युक्ते बुद्धिगुहायाम् अथवा अन्तःकरणगुहायाम् इति वदामः खलु। अन्तःकरणे
बुद्धि बुद्धिगुहायाम् इत्यपि वदामः खलु। एवम् अन्तःकरणे कथं वर्तते, चैतन्यरूपेण वर्तते। अन्तःकरणे चैतन्यरूपे वर्तते। नीलकण्ठव्याख्यायामपि बुद्धिगुहायाम् इति ते लिखन्ति। नीलकण्ठव्याख्या बुद्धिगुहायाम् इति। बुद्धिगुहायां हृद्देशे हे अर्जुन तिष्ठति। हे अर्जुन, अर्जुनशब्दस्यापि अत्र शङ्करभाष्ये कश्चित् विशेषः तत्र लिखितः। कः विशेषः? अर्जुनशब्दस्य अर्थः कः इति शङ्कराचार्याः लिखन्ति। अर्जुन शुक्ल अन्तरात्मस्वभावः इति ते लिखन्ति। शुक्लान्तरात्मस्वभावः। शुक्ल इत्युक्ते विशुद्ध, विशुद्ध अन्तरात्मस्वभावः, विशुद्धान्तःकरणः। अर्थात् तव अन्तःकरणम् अत्यन्तं विशुद्धम्। अत्र क्लेशाः न सन्ति। अविद्या अस्मिता, अविद्या इत्युक्ते वर्तते अस्मिता रागद्वेषादिक्लेशाः न सन्ति इति। विशुद्धान्तः शुद्धबुद्धिः इति। अत्र ऋक्संहितायाः मन्त्रमपि उदाहरन्ति शङ्कराचार्याः। तत्र अर्जुनशब्दस्य अर्थः कः? शुक्लवर्णः। शुक्लवर्णः इत्युक्ते न केवलं शरीरस्य वर्णमधिकृत्य, अपि तु अन्तःकरणस्य शुद्धत्वम् अधिकृत्य वदति। किं? त्वं विशुद्धान्तःकरणः, शुक्ल अन्तःकरणस्वभावः अथवा शुद्ध अन्तःकरणस्वभावः इति अत्र विषयः। त्वं हे अर्जुन, तादृशः हे अर्जुन, ईश्वरः सर्वभूतानां हृद्देशे अन्तःकरणे बुद्धिगुहायां तिष्ठति। किं करोति? ईश्वरः न केवलं बुद्धिगुहायां तिष्ठति। न ईश्वरः इत्युक्ते सर्वव्यापी, सर्वान्तर्यामी, सर्वव्यापी। यद्यपि सर्वत्र तिष्ठति, अन्तःकरणे तिष्ठति इति किम्, कस्मात् कारणात् उक्तम् इत्युक्ते अन्तःकरणे एव अभिव्यक्तो भवति इति। ईश्वरः ईश्वरस्य उत्तमम् अभिव्यक्तिस्थानं किम् इत्युक्ते अन्तःकरणमेव। ईश्वरः पादे वा हस्ते वा अभिव्यक्तः न भवति खलु। ईश्वरतत्त्वं बुद्धिगुहायामेव अभिव्यक्तं भवति। अत एव हृद्देशे तिष्ठति। यद्यपि सर्वत्र चैतन्यं व्याप्य तिष्ठति, चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगति इति वयं पठामः खलु। एवं चितिरूपेण, चैतन्यरूपेण सर्वं व्याप्य सर्वत्र चेतन अचेतन सर्वेषु सर्वेषु दृश्यमानपदार्थेषु सर्वत्रापि व्याप्य यद्यपि तिष्ठति, तदापि बुद्धिगुहायां किम् अभिव्यक्तं भवति इति अत्र विषयः। अभिव्यक्तः भवति। अत एव हृद्देशे इति उक्तम्। यद्यपि हृद्देशे इत्युक्तं, केवलम् अत्र अभिव्यक्तिस्थानम् इति ज्ञातव्यम्। किं करोति तत्र स्थित्वा? भ्रामयन् सर्वभूतानि, सर्वभूतानि भ्रामयति। भ्रमति इत्युक्ते स्वयं भ्रमति। भ्रामयति इत्युक्ते यथा कश्चित् स्टेज् उपरि कश्चित् कश्चित् डेमान्स्ट्रेटर् वा अन्यः कश्चित् प्रदर्शकः किम् आगत्य यन्त्राणि प्रदर्शयति खलु। एवम् अयं यन्त्रः एवं कार्यं करोति, इदं यन्त्रम् एवं कार्यं करोति, इदं यन्त्रं कार्यम् एवं करोति इति। यन्त्राणि यथा भवन्ति, यन्त्राणां शक्तिः यथा भवति, तदनुसारेण सः कर्माणि तत्र करोति खलु। एवं भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया, यन्त्रारूढानि इव, यन्त्राणि आरूढानि इव इति शङ्कराचार्याः तत्र लिखन्ति। लोके तथा ते एवमपि लिखन्ति, यथा लोके कश्चित् मायावी इति। भ्रामयन् सर्वभूतानि परतन्त्राणि मायया छद्मना सूत्रसञ्चारादि यन्त्राधिष्ठितानि इति शब्दः। यथा दारुकृतपुरुषादीनि यन्त्रारूढानि मायया भ्रामयन् तिष्ठति। दारु इत्युक्ते वुड्। दारुकृतयन्त्राणि, सम् वुडन् ग्याजेट्। पूर्वस्मिन् काले कीदृशानि यन्त्राणि आसन् इति वयं सम्यक् न जानीमः। कानिचन दारु निर्मितानि यन्त्राणि आसन् इति ज्ञातव्यम्। यथा इदानीन्तनकाले अनेकानि यन्त्राणि नूतनानि सन्ति। पूर्वकाले अपि दारुनिर्मितयन्त्राणि आसन्। एवं तेषां भ्रामणं कः करोति? कश्चित् अन्यः, कश्चित् तस्य उपयोजकः कश्चित् वर्तते खलु, तेषां प्रयोजकः, सः तान् भ्रामयति। अथवा कश्चित् मायावी इत्यपि कश्चित् कुत्रचित् व्याख्या वर्तते। यन्त्रारूढानि कश्चित् मायावी, नीलकण्ठ न
मधुसूदनव्याख्यायां यथा मायावी भ्रामयति इति ते लिखन्ति। मायावी इत्युक्ते छद्मना भ्रामयति इति। छद्म इत्युक्ते डिसीट् इति। अत्र डिसीट् किमपि नास्ति, परन्तु भ्रामयति इत्युक्ते सर्वाणि भूतानि सः एव भ्रामयति, यन्त्रारूढानि इव। यन्त्रं शब्दस्य अर्थः कः? अस्माकं शरीरमेव यन्त्रम्। अस्माकं शरीरमेव यन्त्रं, शरीरे आरूढः कः इत्युक्ते जीवः। अन्तःकरणावच्छिन्नं चैतन्यं जीवः खलु। अन्तःकरणेन सह तादात्म्यं प्राप्नोति। अहमेव इदम्, इदं शरीरम्, अयम् इदं शरीरमेव अयम् अहम् इति। एवम् अहं प्रत्ययः अथवा अहं भावना तत्र शरीरे वर्तते। शरीरेन्द्रियसङ्घाते यावत् पर्यन्तं वर्तते तदा तावत्पर्यन्तं जीवत्वं। जीवः इत्युक्ते अन्तःकरण अवच्छिन्नं। तेन सह तादात्म्यं प्राप्नोति। स एव जीवः। अत्र जीवाः उक्ताः यन्त्रारूढानि। भ्रामयन् सर्वभूतानि यन्त्रारूढानि इत्युक्ते शरीरेन्द्रियसङ्घातमेव, सङ्घातः एव यन्त्रम्। तादृशानि यन्त्राणि सन्ति। यन्त्रारूढानि सर्वाणि भूतानि इति अर्थात् सर्वे जीवाः यन्त्रारूढ यन्त्राणि इव वर्तन्ते। यन्त्राणां चालकः कः इत्युक्ते ईश्वरः चालकः इति। अर्थात् इदानीं कश्चन प्रश्नः उदेति। वयम् अनेकानि कर्माणि कुर्मः, अनुदिनम् अनेकानि कर्माणि कुर्मः। शुद्धानि कर्माणि भवन्ति, अशुद्धानि कर्माणि भवन्ति। तेषां पुण्यं वा पापं वा भवति। यदि ईश्वरः एव सर्वाणि भूतानि भ्रामयति, तदानीं एतेषां कर्मणां फलं केन अनुभोक्तव्यम्? कर्मणां फलं पुण्यं वा पापं वा केन अनुभोक्तव्यं? पुण्यपापानि सर्वाण्यपि ईश्वरस्य अकौण्ट् मध्ये गच्छन्ति वा इति प्रश्नः। ईश्वरः एव तेषां यदि ईश्वरः एव कर्ता चेत् ईश्वरेण एव भोक्तव्यं भवति। पापं वा पुण्यं वा ईश्वरेण एव भोक्तव्यं भवति इति प्रश्नः उदेति। अत्र अस्माभिः ज्ञातव्यं पूर्वाचार्यैः अपि एवम् उदाहरणतया सूर्यस्य यथा सूर्यः सर्वलोकस्य चक्षुः इति सूर्यकान्तिः सर्वत्र पतति। सूर्यस्य आलोके वयम् अस्माकं कर्माणि कुर्मः, परन्तु अस्माकं कर्मभिः सूर्यः न निबध्यते। अथवा एलेक्ट्रिसिटी एलेक्ट्रिसिटी दृष्टान्तं ददति आधुनिकाः आचार्याः। एलेक्ट्रिसिटी सर्वेषु यन्त्रेषु वर्तते। यन्त्रस्य स्वरूपानुसारेण एव एलेक्ट्रिसिटी तत्र कार्यं करोति। यद्यपि एलेक्ट्रिसिटी सर्वेषु यन्त्रेषु वर्तते, विद्युत् शक्तिः सर्वेषु यन्त्रेषु वर्तते, तथापि कस्मिंश्चित् यन्त्रे उष्णम् उत्पादयति, कस्मिंश्चित् यन्त्रे शैत्यम् उत्पादयति, कस्मिंश्चित् यन्त्रे फ्यान् इत्यादिकं भ्रामयति। इत्येवं यन्त्राणां स्वभावानुसारेण एव कर्माणि भवन्ति खलु। तत्र ईश्वरस्य प्रसक्तिः एव एलेक्ट्रिसिटी प्रसक्तिः नास्ति। सर्वेषु यन्त्रेषु यद्यपि वर्तते, तथापि तेषां कर्मसु तत्र तस्य प्रसक्तिः नास्ति। अत्र स्वभावः एव तत्र स्वभावस्य एव प्राधान्यं भवति। यथा मनुष्यस्य स्वभावः भवति, तदनुसारेण एव भवन्ति इति अस्माभिः ज्ञातव्यम्। यन्त्रारूढाः वयं सर्वे अपि इत्येवं यन्त्रारूढानि मायया। अत्र ईश्वरस्य मनुष्याणां पापपुण्यप्रसक्तिः ईश्वरस्य न भवति। एलेक्ट्रिसिटी एव केवलं चालकः भवति, परन्तु अस्माकं पापपुण्यानां लेपः ईश्वरस्य न भवति इति अत्र विषयः। किमपि अन्यत् वर्तते वा? ओके। लोके कश्चित् मायावी यन्त्राणि भ्रामयति एव। अनन्तरश्लोकं पठतु श्रीनिवास। तमेव शरणं गच्छ। तमेव शरणं गच्छ सर्वभावेन भारत, तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। तम् एव शरणं गच्छ सर्वभावेन हे भारत, तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। अत्रापि तमेव शरणं गच्छ, ईश्वरः इति। एतावत्पर्यन्तं श्रीकृष्णः किम् उक्तवान्? पूर्वश्लोकेषु सर्वकर्माणि मयि सन्न्यस्य मत्परः मच्चित्तः इति अहम् इति उक्तवान्।
अहमिति तत्र प्रथमः उत्तमपुरुषः प्रयोगः आसीत्। मयि सर्वाणि कर्माणि सन्न्यस्य मयि चित्तं स्थापय इत्येवं तत्र उत्तमपुरुषस्य प्रयोगः आसीत्। परन्तु अत्र एकषष्टितमश्लोके एवमेव द्विषष्टितमश्लोके एकषष्टितमश्लोके ईश्वरः सर्वभूतानाम् इति तृतीय न थर्ड पर्सन इति आङ्ग्लभाषायां प्रथमपुरुषस्य प्रयोगः अत्र कृतः। अत्रापि तमेव शरणं गच्छ इति प्रथमपुरुषप्रयोगः दृश्यते। अत्र पूर्वश्लोकेषु मां मां माम् इति उक्तवान् खलु, मामेव शरणं गच्छ इति, मामेव शरणं गच्छ इति। तत्र अहं कः, ईश्वरः कः इति प्रश्नः अस्माकं मनसि आगच्छति। अत्र तत्र मोहः मास्तु। अहम् इति शब्देन अपि श्रीकृष्णः तत्र प्रत्यगात्मनः अथवा परब्रह्मणः किं मया अस्माभिः बहुवारं चर्चितं खलु, परब्रह्मणः मौत्पीस् रूपेण, मुखरूपेण परब्रह्म इत्युक्ते शुद्धचैतन्यस्वरूपं न वदति न शृणोति, किमपि तत्र कर्म न भवति। अतः परब्रह्मणः मुखरूपेण वाग्रूपेण श्रीकृष्णः वदति मां मां माम् इति। अत्र ईश्वरः इत्युक्ते ईश्वरस्य जगतः निर्माता, जगतः नियन्ता, कर्मफलप्रदाता इत्यादि गुणाः सन्ति खलु। शुद्धब्रह्म इत्युक्ते निर्गुणम्, ईश्वरः इत्युक्ते सगुणं। तत् वयम् अस्माभिः ज्ञातव्यं। निर्गुणं ब्रह्म सगुणं ब्रह्म इति। सगुणब्रह्म इत्युक्ते ईश्वरः, निर्गुणब्रह्म इत्युक्ते सत्यं ज्ञानमनन्तं ब्रह्म इति। एवम् अत्र तमेव शरणं गच्छ, तमेव शरणं तमेव इत्युक्ते तम् ईश्वरमेव, त्वं शरणम् इत्युक्ते त्वमेव आश्रयं गच्छ। शङ्कराचार्याः लिखन्ति संसार आर्ति हरणार्थमिति लिखन्ति। संसार आर्ति, संसारः इत्युक्ते संसरणं, जन्ममरणचक्रे संस्मरणं, तस्य निवारणं, तस्मिन् भ्रमणे, तत्र एवं भ्रमणे महती आर्तिः वर्तते। तस्याः हरणार्थं, संसारस्य आर्तिहरणार्थमिति ते लिखन्ति। हरणार्थं आर्तिहरणं कथं भवति इत्युक्ते ईश्वरानुग्रहादेव किं भवति, ज्ञानप्राप्तिः भवति इति अत्र विषयः। सर्वभावेन हे तमेव शरणं गच्छ, सर्वभावेन इत्युक्ते सर्वात्मा इत्युक्ते मनसा वाचा कर्मणा इति। मनसा वाचा कर्मणा तत् तमेव, तम् ईश्वरम् एव शरणं गच्छ, आश्रयं प्रापय। हे भरतवंशोत्तम, हे भारत इत्युक्ते भरतवंशोत्तम। किं भवति तत्र शरणागत्या इत्युक्ते तत्प्रसादात् इत्युक्ते ईश्वरानुग्रहेण एव ज्ञानोत्पत्तिः इति। ईश्वरानुग्रहेण एव ज्ञानोत्पत्तिः। यदि सर्वमपि प्रकृतेः वशे वर्तते तर्हि शास्त्रस्य स्थानं किम्? यदि सर्वमपि प्रकृतेः वशे वर्तते, प्रकृतिः एव अस्मान् सर्वान् अपि यन्त्रारूढानि इव भ्रामयति इति चेत् तदानीं शास्त्राणां किं प्रयोजनं? शास्त्राणाम् अनर्थक्यं भवति इति खलु। अतः शास्त्राणाम् अनर्थक्यं नास्ति, ईश्वरप्रसादः, ईश्वरस्य अनुग्रहः अत्र अपेक्षितः इति अत्र विषयः। ईश्वरानुग्रहेण एव ज्ञानोत्पत्तिः। अत एव शास्त्राणां प्राधान्यम्। शास्त्राणि किं वदन्ति? ईश्वरस्य तत्त्वं वर्णयन्ति। एवमेव ईश्वरप्रसादेन अस्माकं चित्तशुद्धिः भवति, ज्ञानप्राप्तिः, चित्तशुद्धिद्वारेण ज्ञानप्राप्तिः इत्यादिकं वर्तते खलु। एवं तत्प्रसादात् परां शान्ति इत्युक्ते प्रकृष्टां शान्ति। शान्ति इत्युक्ते अत्र किं, सर्वेषां कर्मणाम् उपरमः इत्येवम्। उपरमः इत्युक्ते कर्माणि न करोति इति न, कर्मलेपः न भवति इति, कर्मलेपः न भवति। एवमेव स्थानं प्राप्स्यसि शाश्वतं। स्थानम् इत्युक्ते विष्णोः, तद्विष्णोः परमं पदम् इति वदामः खलु। शङ्कराचार्याः तदेव लिखन्ति, विष्णोः परमं पदम् इति लिखन्ति। स्थानं यत्र मोक्षं प्राप्ताः जनाः यत्र वसन्ति, मोक्ष तत्र स्थाने किमपि स्थानं नास्ति। तत्र अस्माभिः एतदपि सर्वदा मनसि स्थापितव्यम्। मोक्षाख्यं स्थानं किमपि नास्ति। मोक्षः इत्युक्ते तत्र अस्माकं मनसि एव अत्रैव स्थित्वा मोक्षः इति खलु अस्माकं सिद्धान्तः। मोक्षमिति कुत्रचित् गन्तव्यः प्रदेशः नास्ति, किमपि स्थानं नास्ति इति। अत्र स्थानमित्युक्ते मुक्ताः जनाः तस्याम् अवस्थायां तिष्ठन्ति इति।
स्थानं न अत्र। स्थानमित्युक्ते काचित् अवस्था, काचिदवस्था सर्वत्र ब्रह्मदृष्टिः भवति, एवं मनुष्यः भवति। स्थानं प्राप्स्यसि शाश्वतं, शाश्वतं स्थानं, शाश्वतम् इत्युक्ते नित्यं, तत्र नित्यं ब्रह्म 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 ब्रह्मवित् ब्रह्मैव भवति इति उक्तं खलु। ब्रह्मवित् ब्रह्मरूपेण एव सुखं तिष्ठति इति। कदा तिष्ठति? यदा ईश्वरानुग्रहात् ज्ञानोत्पत्तिः भवति, तदानीम् एवं विष्णोः परमं पदं प्राप्य तत्र तस्याम् अवस्थायां सः तिष्ठति इति अत्र विषयः। मोक्षं नाम कश्चित् तत्र प्रदेशं, स्थानं नाम कश्चित् प्रदेशः वर्तते इति न चिन्तनीयम्। एवम् अत्र इदानीं विरमामः। कश्चित् प्रश्नः वर्तते वा? आचार्य, प्रश्नः नास्ति आचार्य। तर्हि विरमामः। हरिः ओम् तत्सत्।